एकादशस्कन्धः अथैकोनविंशोऽध्यायः 19th chapter from श्लोका 1. श्रीभगवानुवाच यो विद्याश्रुतसम्पन्न आत्मानानुमानिकः मायामात्रमिदं ज्ञात्वा ज्ञानं च मयि सन्न्यसेत् ज्ञानिनस्त्वहमेवेष्टः स्वार्थो हेतुश्च सम्मतः वर्गश्चैवापवर्गश्च नान्योऽर्थो मदृते प्रियः ज्ञानविज्ञानसंसिद्धाः पदं श्रेष्ठं विदुर्लभम् ज्ञानी प्रियतमोऽतो मे ज्ञानेनासु बिभर्ति माम् तपस्तीर्थं जपोदानं पवित्राणि तराणि च नालं कुर्वन्ति तां सिद्धिं ज्ञानकलया कृता तपस्तीर्थं जपोदानं पवित्राणि तराणि च नालं कुर्वन्ति तां सिद्धिं या ज्ञानकलया कृता तस्मात् ज्ञानेन सहितं ज्ञात्वा स्वात्मानम् उद्धव ज्ञानेन सहितं ज्ञात्वा स्वात्मानम् उद्धव तस्मात् ज्ञानेन सहितं ज्ञात्वा
भज मां भक्तिभावितः ज्ञानविज्ञानयज्ञेन मामिष्ट्वा आत्मानमात्मनि सर्वयज्ञपतिं मां वै संसिद्धिं न योगमन् त्वयि उद्धवाश्रयति यस्त्रिविधो विकारः मायान्तरा आपतति नाध्यपवर्गयोर्यत् जन्मादयोऽस्य यदमीतवतस्य किं स्युः आद्यन्तयोर्यदसतोऽस्ति तदेव मध्ये उद्धव उवाच ज्ञानं विशुद्धं विपुलं यदैतत् वैराग्यविज्ञानयुतं पुराणम् आदि विश्वेश्वर विश्वमूर्ते त्वद्भक्तियोगं च महद्विमृग्यम् उद्धवोवाच ज्ञानं विशुद्धं विपुलं यथैतत् वैराग्यविज्ञानयुतं पुराणम् आचार्य विश्वेश्वर विश्वमूर्ते त्वद्भक्तियोगं च महद्विमृग्यम् तापत्रयेणाभिहतस्य घोरे सन्तप्यमानस्य भवाध्वनीश पश्यामि नान्यच्छरणं तवाङ्घ्रिद्वन्द्वातपत्रात् अमृताभिवर्षात्
दष्टं जनं सम्पतितं बिलेऽस्मिन् कालागिना क्षुद्रसुखोरुतर्षम् समुद्धरेणं कृपया पवर्ग्यैः वचोभिरासिञ्च महानुभाव श्रीभगवानुवाच इत्थमेतत्पुरा राजा भीष्मं धर्मभृतां वरम् अजातशत्रुः पप्रच्छ सर्वेषां नोऽनुसृण्वताम् निवृत्ते भारते युद्धे सुहृन्निधन विह्वलः कृत्वा धर्मान् बहून् पश्चात् मोक्षधर्मान् अपृच्छत् तानहं ते अभिदास्यामि देवव्रतमुखात् श्रुतान् ज्ञान वैराग्य विज्ञान श्रद्धा भक्ति उपबृंहितान् न वैकादश पञ्चत्रीन् भावान् भूतेषु येन वै ईक्षेतात् हि कमप्येषु तज्ज्ञानं मम निश्चितम्
एतदेव हि विज्ञानं न तथैकेन येन यत् इति उत्पत्त्यप्ययान् पश्येत् भावानां त्रिगुणात्मनाम् इति उत्पत्ति अप्ययान् पश्येत् भावानां त्रिगुणात्मनाम् आदौ अन्ते च मध्ये च सिद्ध्यात् सिद्ध्यं यदन्वियात् पुनः तत्प्रतिसङ्क्रामे यच्छिष्येत तदेव सत् श्रुतिः प्रत्यक्षमैतिह्यम् अनुमानं चतुष्टयम् प्रमाणेषु अनवस्थानात् विकल्पात् स विरज्यते कर्मणा परिणामित्वात् आविरिञ्ज्यात मङ्गलम् विपश्चिन् अश्वरं पश्येत् अदृष्टमपि दृष्टवत् कर्मणा परिणामित्वात् भक्तियोगः पुरैवोक्तः प्रीयमाणाय तेन पुनश्च कथयिष्यामि मद्भक्तेः कारणं परम् श्रद्धावृतकथायां मे शश्वन्मदनुकीर्तनम् परिनिष्ठा च पूजायां स्तुतिभिः स्तवनं मम श्रद्धामृतकथायां मे
आदरः परिचर्यायां सर्वाङ्गैरभिवन्दनम् मद्भक्तपूजाभ्यधिका सर्वभूतेषु यन्मतिः मदर्थेषु अङ्गचेष्टा च वचसा मदगुणेरयन् मयि अर्पणं च मनसः सर्वकाम विवर्जनम् मदर्थे अर्थपरित्यागः भोगस्य च सुखस्य च इष्टं दत्तं हुतं जप्तं मदर्थं यद्व्रतं तपः एवं धर्मैः मनुष्याणाम् उद्धव आत्मनिवेदिनाम् मयि सञ्जायते भक्तिः कोऽन्योऽर्थोऽस्यावशिष्यते यदा आत्मनि अर्पितं चित्तं शान्तं सत्त्वोपबृंहितम् धर्मं ज्ञानं स वैराग्यम् ऐश्वर्यं च अभिपद्यते यदर्पितं तद्विकल्पे इन्द्रियैः परिधावति रजस्वलं चासन्निष्टं चित्तं विद्धि विपर्ययम् धर्मो मद्भक्तिकृत् प्रोक्तः ज्ञानं चैकात्यदर्शनम्
गुणेषु असङ्गो वैराग्यम् ऐश्वर्यं च निबाधयः श्रीहरये नमः श्री हरे नमः गोपिका जीवन स्मरण